क्षेत्राणि वेलायामृत शुभं भवतु, शुभं भवतु, शुभानि भवन्तु। नमस्कार कर। महात्रिगुणाधिपते नमः, उमा महेश्वराभ्यां नमः, शची पुरंदरेभ्यो नमः, लक्ष्मी नारायणभ्यो नमः, श्री गुरु चरण कमलेभ्यो नमः, मातृपितृ चरण कमलेभ्यो नमः, इष्ट देवताभ्यो नमः, कुल देवताभ्यो नमः, ग्राम देवताभ्यो नमः, सर्वेभ्यो देवेभ्यो नमः, प्रधान पुरुषाय नमः, सदाशिवाय भद्रेश्वराय नमो नमः। ॐ वरुणेस्तम्भनमासि वरुणेस्य ऋत सदनवासि वरुणेस्य ऋत सदनवासि वरुणाय नमः। वरुण घटे जल दान पूज्या वरुणाय नमः। ॐ भूरासि भूमिरासि दितिरासि विश्वधाया विश्वस्य भुवनस्य पृथिवी दक्ष पृथिवी मायसि तम्ब। भूराशि भूमिराशि दितिराशि विश्वधाया विश्वस्य भुवनस्य पृथिवी दक्ष पृथिवी माहिषि धन्यामसि धेनुहि यज्ञा धेनुहि यज्ञवती धेनुहि यज्ञवतिना आजो ब्रह्मण पुनर्वती सिन्धव गङ्गेश्च यमुनेश्चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलश्री सन्निधे भव कुरुक्षेत्रमया गङ्गा प्रभास पुष्कराणि च एतानि पुण्यस्थानि पूर्णादपि परापत सुपर्णा पुनरापत। पूर्ण वैष्णवाय नमः। ॐ जाफराणि अफलाय स पुष्पिणी च बृहस्पतिनो प्रसञ्च वृचं च। ॐ सिन्दुरेव प्रधानेषु घनागोवातमप्रत्यय प्रत्ययं गुहा घृतस्य धारा अरिष्टकाष्ठाभिन्नमानाः। ॐ जलहारो जमोदग्नि सधायि मेधायि कामायो प्रतिगुण्यन्ति स च बलेन च। ॐ परिधास्य यशोधासि दीर्घायत्ताय वल्लाय वक्षसि जलनिष्ठा परिधासाय ते नमः। यज्ञोपवीतं परम पवितं प्रजापते असहस पुरस्ता आयुषमग्नि प्रतिमुच शुभ्रः यज्ञोपवीत बलमास्तु तेह। काण्डात् कुर्वन्ति पुरुषा पुरुषस्त्री हेमान्द्रपतेन सहसेन सतेन च। हा, दिय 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 कामदेव। ॐ गणानां त्वा गणपति हवामहे, प्रियाणां त्वा प्रियपति हवामहे, निधीनां त्वा निधिपतिं हवामहे। वसु मम गणपते नमः। गणपति मा भयामि। गणपते अत्रागच्छत। ॐ वरुणेस्तम्भनमसि वरुणेस्य ऋत सदनवासि वरुणेस्य ऋत सदनवासि वरुणाय नमः। वरुणमा भयामि। वरुणाय अत्रागच्छत। ॐ नाकृष्णेन रजसा वर्तमाननिवेशेन मामूतं च हिरण्मयेन रथेन देवो जाति भुवनानि पश्य। आदित्यादि नवग्रभ्यो नमः। आदित्यादि नवग्रहमावयामि। आदित्यादि नवग्रभ्यो अत्रागच्छतः। ॐ तातारमिन्द्र मवितारमिन्द्रं हविहंसाश्रैन्द्रादि दशदिगपालाय नमः। इन्द्रादि दशदिगपालमाभयामि। इन्द्रादि दशदिगपालेभ्यो अत्रागच्छतः। ॐ नमः अम्बे अम्बे अम्बालिके नमानैतिकस्य नमः स्वस्व सुनितिका कापल्यवासिनं ग्रामदेवताय नमः। ग्रामदेवतीमाभयामि। वरुणे। वरुणे देव्यै ह्यमण्डले अत्रागच्छः यगच्छ इह तिष्ठः अत्राधिष्ठान कुरु मम पूजा गृहाणा या पूजा करिष्यामि तावदो शनिदो भवः। आवाहन संस्थापन सन्निधान सकलीकरण अवगुण्ठन हृदयाय नमः, शिरसे स्वाहा, शिखाय वसट, कवचाय नमः, नेत्रदयाय वसट, करतलेभ्यो अस्त्रापन मम ज्योति ज्योतिषाः। टिके रह बापा हो। मन ज्योति ज्योतिषा मार्जन्तनिष्ठो सत्यं दधातु। लम्बोधराय वक्रतुण्डाय धीमहि तन्नो प्रचोदयात्। गणपत्यादि द्वाविंशदेवताभ्यो सूत्राणां ॐ गणानां त्वा गणपति हवामहे, प्रियाणां त्वा प्रियपतिं हवामहे, निधीनां त्वा निधिपतिं हवामहे। वसु ममः आहमजानि गर्भधाम त्वमजासि गर्भधाम। ॐ गणपते नमः। गणपत्यादि द्वाविंशदेवताभ्यो यमण्डले आसनमासनं समर्पयामि। गणपत्यादि द्वाविंशदेवताभ्यो यमण्डले पादासनं समर्पयामि। गणपत्यादि द्वाविंशदेवताभ्यो पाद्यं समर्पयामि। अर्घ्यं स्वाहा, अर्घ्यं स्वाहा, आचमन्यं श्रद्धाय अर्घ्य आचमन्यं श्रद्धाय नमः। पञ्चान्तेन पञ्चनद्या सरस्वती सरस्वती पञ्चदा सुदेवी भवत इत्येतद्रावणकालस्य विद्युत्संज्ञानि सुतरसि तेजसि धामनसि ब्रह्मसिद्धा त्वया उतोधिपयं परिपूर्यं नमः। मधुवाता वितयते मधुर्गं मधुचिन्तं मधु मधुवाता वितयते मधुर्गं मधुभुर्भुवस्व। पञ्चवित्रवेदाः। तत्राभागवताभ्यो द्वाविंशदेवताभ्यो पञ्चामुखेन।